कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। हे भगवान श्री कृष्ण, हम आपके शरण में रहते हैं। हे वासुदेव के पुत्र श्री कृष्णा, आप परमात्मा हैं, क्लेशों को हरने वाले। हे कृष्णा, आपको हमारा प्रणाम है। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। हे भगवान श्री कृष्ण, हम आपके शरण में रहते हैं। हे वासुदेव के पुत्र श्री कृष्ण, आप परमात्मा हैं।